निषिद्धमप्याचरणीयमापदि क्रिया सती नावति यत्र सर्वथा। घनाम्बुना राजपथेहि पिच्छिले क्वचित् बुधैरप्यपथेन गम्यते। सदा अपथं विहाय सपथं गन्तुकामः संस्कृतस्निग्धं शपथं च स्वीकृत्य वार्तावल्याः अभिनवमङ्कं प्रस्तोतुकामः उपस्थितः नारायणदत्तमिश्रः अहम् अभिवादये प्रियदर्शकान्। संस्कृत राजपथं किं वा संस्कृत सुपथं सेवितुकामाः पुनरपि समुपस्थिताः वयम्। अहमेषा सत्यप्रियापि नौमि सर्वान् सुहृददर्शकान्। दर्शकाः, संस्कृत भाषा निस्संशयं सुविलसिता अस्ति सूक्तिवैविध्यान्वितैः सुभाषितैः यैः भवन्ति सम्प्रेरिताः समे अपि मानवाः। आम्, अत एव प्रेरणार्थम् आदौ वयम् आरभामहे सुभाषितप्रस्तुत्या एव। सर्वेषां कर्मणां तात फले नित्यमनित्यता अनित्यमिति जानन्तो न भवन्ति भवन्ति च। सभी कर्मों के फल में सदा अनिश्चितता रहती है। इस अनिश्चितता को जानते हुए भी बुद्धिमान कर्म करते हैं और वे कभी सफल होते हैं, कभी असफल होते हैं, पर कर्म विमुख नहीं होते। There is always uncertainty in the results of all actions. Despite knowing this uncertainty, intelligent people perform their actions and sometimes they succeed. Sometimes they fail, but they never turn away from their actions. सत्यप्रिये सत्यं तथ्यं च प्रतिपादयन्ति अस्मदीयानि सुभाषितानि येषाम् अर्थमात्रं संतिष्ठते सर्वकालार्थं सुप्रतिष्ठितम्। नारायणदत्त, सर्वकालार्थं तु प्रेरयन्ति विशिष्टाः घटनाः एव। अतएव साप्ताहिकीः विशिष्टघटनाः संक्षिप्य प्रस्तूयन्ते प्रवाहि वार्ताः एताः। प्रधानमंत्री नरेंद्र मोदी फ्रांस संयुक्त राज्य अमेरिका देशयोः महत्वपूर्णां यात्रां सम्पाद्य स्वदेशं प्राप्तवान्। एतस्मिन् यात्रावधौ प्रधानमंत्री मोदी फ्रांस देशस्य राष्ट्रपतिम् इमैनुएल मैक्रोन् इत्येतम् अथ संयुक्त राज्य अमेरिकीयं राष्ट्रपतिं डोनाल्ड ट्रम्प इत्येतं च सम्मिल्य विभिन्नेषु द्विपक्षस्तरीयेषु महनीय वैश्विक प्रकरणेषु च चर्चां सम्पादितवान्। प्रधानमंत्री महत्वपूर्ण यात्राक्रमे अनेक प्रमुख विषयान् समेत्य प्रवर्धमान अर्थव्यवस्था वैशिष्ट्यं निरूपयन् भारतं लोकप्रिय वैश्विक निवेश गन्तव्यत्वेन ख्यापितवान्। असौ उद्घोषयत् यत् भारते निवेशार्थं सर्वोत्तमः कालः एषः इति। लोकसभायाः अध्यक्षः ओम बिरला इत्यसौ वित्तमन्त्री पदासीनया निर्मला सीतारामन् वर्यया प्रस्तुतम् ऐषमः आयकर विधेयकम् अधिकृत्य विचारणायै 31 सदस्यात्मिकीं प्रवरसमितिं संघटितवान्। भाजपा इत्येतस्य दलस्य सांसदः बैजयन्त पाण्डा इत्येषः समितेः अध्यक्षः निर्धारितं गतः। मणिपुरस्य मुख्यमंत्री वीरेन सिंहः गते रविवासरे राज्यपालम् अजय कुमार भल्ला इत्येतं सम्मिल्य स्वपदात् त्यागपत्रं प्रायच्छत्। राज्यपालवर्येण राष्ट्रपति महोदयायै एतत्सम्बद्धं प्रतिवेदनमपि प्रेषितम्। अथ मणिपुरराज्ये गुरुवासरात् प्रभृति एव राष्ट्रपतिशासनं प्रवर्तितम्। दिल्ल्यां प्रशासनस्य संघटनम् उद्दिश्य विधानसभा निर्वाचने प्रबल विजयम् अवाप्तवतः भाजपा इत्येतस्य दलस्य मन्त्रणाक्रमः अनवरतं समाचर्यमाणः अस्ति। आकल्यते यत् सप्ताहाभ्यन्तरे एव दिल्ल्यां नवप्रशासनस्य संघटनं भविष्यति इति। न हि ज्ञानेन सदृशं पवित्रमिह विद्यते इत्येतं विषयम् आश्रित्य प्रयागराजस्थलीये महाकुम्भे शिक्षा संस्कृत्युत्थानन्यासपक्षतः एकमासात्मकः ज्ञानमहाकुम्भः आयोजितं गतः, यत्र डॉक्टर अतुल कोठारी, कृष्णगोपाल इत्येतादृशाः शिक्षाविदः उपस्थिताः अभवन्। तीर्थराजे प्रयागराजे अनुष्ठीयमाने महाकुम्भे देश विदेशेभ्यः सनातनधर्मावलम्बिनाम् अनारतम् आगमनं जायमानं। तावत् प्रयागराजे सम्पादित पुण्यावगाहनानां श्रद्धालूनां संख्या 50 कोटितः अपि अधिका सञ्जाता। तृतीयः अखिल भारतीय रूपक महोत्सवः एतस्य मासस्य 11 दिनाङ्कतः 14 दिनाङ्कं यावत् समायोजितं गतः। केन्द्रीय संस्कृत विश्वविद्यालयस्य भोपाल परिसरेण आयोजिते महोत्सवे एतस्मिन् देशस्थाः अनेक संस्कृत संस्थाः स्वस्वरूपक प्रस्तुत्यनुगुणं नाट्याभिनयगतं प्रतिभाविशेषं प्रदर्शितवत्यः।
इंग्लैंड दल विरुद्धं क्रिकेट क्रीडायाः त्रिस्पर्धान्वितायाम् एकदिवसीय शृङ्खलायां भारतीयदलेन सर्वाः एव तिस्रा स्पर्धा विजित्य स्वप्रभुत्वपरस्य प्रदर्शनस्य विशेषकीर्तिः सम्प्रसारिता। तृतीयस्पर्धायां शताधिकधावनाङ्कार्जकः अथ स्पर्धाद्वये अपि श्रेष्ठप्रदर्शनं विधाय शुभमन् गिल् इत्यसौ शृङ्खला क्रीडकरूपं सम्मानं समार्जयत्। उत्तराखण्डे 18 दिनानि यावत् अनुष्ठितस्य 38 राष्ट्रियक्रीडासमायोजनस्य सांस्कृतिककार्यक्रमेण सह समापनम् अभवत्। सर्विसेज् इत्येतत् दलम् अत्र शीर्षस्थानं लब्धवत्। समापनसमारोहे मुख्यातिथित्वं भजमानः केन्द्रीयगृहमन्त्री अमितशाहः अग्रिमस्य राष्ट्रियक्रीडासमायोजनस्थलस्य नाम मेघालयस्य आख्याम् उदघोषयत्। प्रवाह प्रसृताः सांसारिक्यः वार्ताः तु बहून् भावान् समुत्पादयन्ति हृदि। प्रिय प्रेक्षकाः, बहूनां भावानां समुद्भवः तु भवति तत्र अपि यत्र बहवः जनाः युगपत् भवन्ति उपस्थिताः। आम्, दर्शकाः जानन्ति एव यद् महाकुम्भावसरे प्रयागराजे कोटिजनाः आगच्छन्तः सन्ति। तत्र च पुण्यावगाहनेन सहैव ज्ञानावगाहनमपि साध्यमानम्। सत्यं प्रिय दर्शकाः, तत्र महाकुम्भस्थले ज्ञानावगाहनार्थं दिव्यः जलराशिः कथं संवर्ध्यमानः इति ज्ञातुं पश्यामः। वृत्तविशेषं हि एतम्। बीजापुरगदेक्षुकार्मुकरुजा चक्राब्जपासोत्पलः बृहग्रस्वविषाणरत्नकलशः प्रोद्यत्कराम्भूर्भुवः। भारतीया सनातन परंपरा शास्त्र परंपरा धृता अस्ति, यत्र शास्त्राणां सम्यक् ज्ञानार्थं शास्त्र पद्धतेः अनुसरणं प्राचीनकालतः एव प्रचलति। तावत् गंगा यमुना सरस्वती इति संगमे समाचर्यमाणे महाकुम्भे अपि अनेकेषु शिविरेषु शास्त्रार्थ संगमः प्रचलति। एतदनु महाकुम्भावसरे युवा चेतना संस्थानस्य मंचेन अपि एका शास्त्रार्थ सभा समायोजिता। पाणिनि कात्यायन पतंजलि इति अस्माकं मुनित्रयं वर्तते। तत्र अस्य मंगलस्य कर्ता कः अस्ति? अस्य मंगलस्य श्री भट्टोजी दीक्षिते अत्र कर्ता अस्ति। श्लोक नाम मंगले तावत् तेषां नाम नास्ति। मया परञ्च अस्माकं वैयाकरण सिद्धांत कौमुद्याः अन्ते एकः श्लोकः वर्तते। तत्रैव महाकुम्भे ज्ञानकुम्भे टीकर माफी स्थलस्य परमहंसाश्रमस्य स्वामी हरिचैतन्य ब्रह्मचारी चरणानां शिविरे अपि ब्रह्मचारिभिः शास्त्रार्थः समाचरितः। अयम् अस्माकं शास्त्रार्थ संगमः समागतः। व्याकरण वेदांत न्यायादि विषयान् अधिकृत्य संचालितायाः शास्त्रार्थ सभायाः समारंभं शास्त्रार्थ संयोजकः डॉक्टर दिव्यचेतन ब्रह्मचारी कृतवान्। शास्त्रार्थ प्रक्रिया प्रारभ्यते अस्माभिः। एते अस्मिन् तीर्थराज प्रयाग क्षेत्रे शास्त्रार्थं करिष्यन्ति। अतोमिति सूत्रमादाय अदन्त नपुंसकलिङ्ग प्रकरणम् अतोमित्यत्र अंगस्य इति षष्ठ्यन्तस्य अधिकारः वर्तते। अंगस्य इति अधिकारः प्रचलति, तस्य षष्ठ्यन्तमस्ति। षष्ठ्यन्तम् अत्र लेखनीयमासीत्, तर्हि कथम् अत्र पञ्चम्यन्तम्? असति विशेषानुशासने विशेषविशेषणवाचकपदयोः समानवचनकत्व समानलिङ्गकत्व नियमः अस्माकम् आचार्येण भट्टोजीदीक्षितेन वृत्तौ अतः अदन् नाम अतो अङ्गात् इति पञ्चम्यन्तं यदस्माकम् आचार्येण कृतं लिखितं तत् साधुरेव अस्ति, तत् नास्ति। शास्त्रार्थ प्रक्रियायां सहभागितां समाचरितैः युवभिः वर्तमानकाले शास्त्रार्थ परंपरायाः आयोजनस्य आवश्यकता सविशेषं निरूपिता। काश्याः या शास्त्रार्थ परंपरा वर्तते
तस्याः परम्परायाः संरक्षणार्थं तत्र स्थलेषु काश्यां बहुत्र इयं परम्परा प्रचलन् वर्तते। इदानीं महाकुम्भावसरे तत्तत्क्षेत्रेषु एवञ्च तत्तस्थलेषु अस्माभिः अयं प्रकल्पः इदानीं सञ्चाल्यते। वयं यदा शास्त्रार्थं कुर्मः तत्र गुरवः वर्तन्ते तान् पुरतः यदि तेषां पुरतः यदि वयं किमपि वदामः तेन निर्भ्रान्तज्ञानं भवति। शास्त्राणां संरक्षणाय संवर्धनाय प्रचाराय प्रसाराय च इयं शास्त्रार्थसभा अत्र आयोजिता। महाकुम्भे ज्ञानकुम्भे अत्र शास्त्रप्रक्रिया द्वारा अपि शास्त्राणां संरक्षणं शास्त्रेषु स्पष्टता इति जायते। छायांकनकारेण सौरभशुक्लेन सह इयं लता वसिष्ठः, प्रयागराजः। विशिष्टप्रस्तुतिक्रमम् इतोपि विशेषयितुं सम्प्रति क्रमः अस्ति साक्षात्कारप्रस्तुतेः। विशिष्ट साक्षात्कार प्रस्तुतिक्रमे अद्य अस्मदीया सहयोगिनी लता वसिष्ठः कम् अतिथिविशेषं समामन्त्रितवती संवादार्थम् इति ज्ञातुम् अग्रे सरामः त्रिज्या प्रभागान्तरवर्तिनीं संवादसरणिं प्रति। नमस्कारः। वार्तावली कार्यक्रमस्य त्रिज्या प्रभागान्तर्गतं महाकुम्भविशिष्टं संवादं साधयितुम् अद्य अस्माभिः सह विशिष्टातिथित्वेन विराजते काशी हिंदू विश्वविद्यालयस्य पूर्व व्याकरण विभागाध्यक्षः प्रोफेसर भगवत शरण शुक्ल महोदयः। नमस्कारः महोदय। वार्तावली कार्यक्रमे भवतः हार्दिकं स्वागतं करोमि। महोदय, तीर्थराजे अत्र प्रयागे महाकुम्भपर्वणः आयोजनं सश्रद्धं समाचर्यमाणमस्ति। किमस्ति तावत् प्रयागराजस्य तीर्थराजत्वेन महत्त्वम् इति वर्णयतु कृपया। एकं पद्यं वर्तते यस्मिन् पद्ये तत्र प्रयागस्य देवतानां कीर्तनं वर्तते। आम्। यदा त्रिवेणीं माधवं सोमं भारद्वाजं च वासुकिं वन्दे क्षयवटं शेषं प्रयागं तीर्थनायकम्। अस्तु। अर्थात् भगवती त्रिवेणी, भगवान् माधवः, सोमनाथः, सोममन्दिरं वर्तते। आमाम्। एवं भरद्वाजः, नागवासुकिः, एवमेव क्षयवटः, तथैव शेषः, शेषनागः, बलराममन्दिरम् अत्र वर्तते। आमाम्। एवं तीर्थराजप्रयागः, एतेषां वर्णनम् अत्र प्राप्यते। माधव विषये, माधव इति शब्दस्य अर्थः कः भवति? मानां धवः इति माधवः। आमाम्। तत्र मा इत्यनेन कस्य ग्रहणं भवति? तो मा च ब्रह्मस्वरूपाया मूलप्रकृतिरीश्वरी। मूलप्रकृतिः या वर्तते सा एव मा वर्तते। नारायणी तस्याः नाम वर्तते। एवं विष्णुमाया सापि कथ्यते, सनातनी सापि कथ्यते। महालक्ष्मी स्वरूपा च वेदमाता सरस्वती, राधा वसुंधरा गंगा तासां स्वामी च माधव। अर्थात् मा इत्यनेन नारायणी अपि कथ्यते, महालक्ष्मी अपि कथ्यते, वेदमाता सरस्वती अपि कथ्यते, राधा अपि कथ्यते। एषा वसुंधरा अपि मा इति शब्देन कथ्यते। सत्यं। तस्य धवः स्वामी माधवः। सत्यं। समेषां स्वामी, समासां स्वामी अत्र माधवः भवति। एवं महत्त्वं वर्तते। आमां। प्रयागे तत्र समेषामपि त्रिदेवानां तत्र अत्र स्थितिः वर्तते। प्रयागे निवसन्ते ते ब्रह्म विष्णु महेश्वराः। कारणं तत् प्रवक्ष्यामि शृणु तत्त्वमितीश्वर इति प्रतिपादितं मत्स्यपुराणे। 5 योजन विस्तीर्णं प्रयागसतुमण्डलम्। अर्थात् 5 योजन एतस्य भूमेः विस्तीर्णं वर्तते, विस्तारः। 5 योजनम् इत्यस्य तत्र एकस्मिन् योजन प्रमाणे तत्र तावत् अधुनातन प्रमाणमध्ये यथा किलोमीटर् इति तस्य प्रमाणं 12 तत्र किलोमीटर् स्वरूपं यद् भवति तत्र 1 योजनं भवति। आम्, सत्यम्। एवं रूपेण तस्य तादृशाः विस्ताराः सत्यम् एतस्य भूमेः वर्तते। सत्यमेव महोदय। तर्हि अत्रैव तीर्थभूमौ तत्र प्रयागराजे महाकुम्भपर्वणः आयोजनं यत् विधीयमानमस्ति, अत्र अवसरे अनेकेषाम् अनुष्ठानानाम् अपि तत्र विशिष्टं वर्णनं प्राप्नोति तत्र अस्माकं सनातनग्रन्थेषु। अत्र भवान् कल्पवासमपि समाचरति। तर्हि कल्पवासानुष्ठानस्य विषये कृपया दर्शकान् वदतु। किम् अस्ति एतत् कल्पवासानुष्ठानं,
किं भवति इति। कल्पवासः इत्यस्य कः अर्थः? आम् सत्यं। कल्पपर्यन्तवासः इति कल्पवासः। सत्यं। यद्यपि कल्पस्य यत् परिमाणं वर्तते, यत् चतुर्युगस्य यदा 1000वारं तत्र आवृत्तिर्भवति तदा तत्र एकं मन्वन्तरं जायते। सत्यं। चतुर्दशमन्वन्तराम् एकः कल्पः भवति। अस्तु। एवमेव तस्य तावत् परिमाणकम् एव तत्र दिनं तावत् परिमाणकमेव रात्रिः भवति। रात्रिः यदा भवति तदा तत्र खण्डप्रलयः जायते। अस्तु। तत्र सर्वस्य स्वरूपम् आदाय अत्र तत्र कल्पः भवति। किन्तु माघमासे तावान् कालः एकस्मिन् मासे एव जायते। तत्र तस्य कल्पपर्यन्तं यत् पुण्यादिकं क्रियते तस्य यत् फलं तत् फलं केवलं मासपर्यन्तम् अत्र वासेन लभ्यते। अस्तु। एवं तत्र यथा पूर्वं कथितं पद्मपुराणे अस्ति, प्रयागे माघपर्यन्तं त्रिवेणी संगमे शुभे निवासः पुण्यशीलानां कल्पवासो हि कथ्यते। अस्तु। तो एवं एतस्य महत्त्वं वर्तते कल्प। आम् तर्हि कल्पवासावधौ ये अनुष्ठानं कुर्वन्तः सन्ति तेषां के नियमाः भवन्ति येषां पालनम् आवश्यकं भवति? तत्र प्रतिदिनं 3 स्नानं करणीयम्। अच्छा अस्तु। प्रातःकाले, मध्याह्नकाले, सायङ्काले। अस्तु। अस्तु। सामर्थ्यं तथा नास्ति, यथा कश्चन वृद्धः वर्तते स तथा न कर्तुं पारयति, किन्तु प्रातः सोऽपि स्नानं कुर्यात्। अस्तु। अथ च प्रतिदिनं दानं देयं यत्किमपि। अस्तु। अथ च यत्किमपि भवितव्यं तावत् अनुष्ठानादिकं करणीयम्। अस्तु। तादृशम् अनुष्ठानं तस्य स्यात्। अस्तु। यत् किमस्माभिः विधेयमस्ति तत्र कश्चन तत्र पुरस्चरणादिकं कस्यापि मन्त्रस्य, अथ च व्रतादिकम् आचरणीयं। सत्यं सत्यं। कस्यचित् पुण्यशालिनः ग्रन्थस्य आवृत्तिः यथा वेदपाठः, पुराणपाठः, विष्णुसहस्रनाम पाठः, गीतापाठः इत्यादिकं सर्वम् आचरणीयं भवति। आमाम्। किन्तु असत्याचरणम्, असत्यभाषणं, दुष्टभाषणं, कस्यचित् उद्वेगकरं भाषणं कस्यचित् कदाचित् स्वप्नेऽपि न भवेत् इति पालनीयम्। अस्तु अस्तु। एतादृशाः नियमाः अत्र अनुपालनीयाः भवन्ति। आमां। सजगतया। अस्तु अस्तु महोदय, तर्हि अत्रान्तरे कल्पवासावधौ अथ महाकुम्भावसरे अपि दानस्य तत्र महत्त्वम् अस्ति। किं कथम् एतत् दानं कुत्र एतस्मिन् विषये वर्णनं प्राप्नोति इति विषये कृपया वदतु। विषये तु दानस्य कृते तु धर्मशास्त्रे एकं प्रकरणमेव वर्तते, दानप्रकरणं। कस्मै दानं देयम्। अस्तु। केवलं तत्र दानं देयं यः अस्माकं प्राप्तं धनं सत्कर्मणि तस्य उपयोगं कुर्यात्। यथा कस्यचित् स्मादीयते, स्वयमेव भुङ्क्ते, तस्य अपव्ययं चेत् कुरुते स तर्हि अस्माकं दानं निष्फलं भवति। अस्तु। अतएव कस्मै दानं दीयते? यः सदाचारी भवति। अस्तु। यः तत्र अनुष्ठानादिकं करोति। अस्माकम् एकं तत्र वर्तते, कस्मै दानं देयते तस्य कृतेपि एकः श्लोकः वर्तते, समम् अब्राह्मणे दानं द्विगुणं ब्राह्मण ब्रुवे अधीते शतसाहस्रम् अनन्तं वेदपारगे। यः अब्राह्मणः वर्तते तस्य कृतेपि दानं देयं, किन्तु तस्य फलं यावत् दानं दीयते तावत् फलमपि लभते। किन्तु यः जात्या ब्राह्मणः वर्तते किन्तु सत्कर्म न करोति तस्मै चेत् दीयते तर्हि द्विगुणं फलं भवितुमर्हति, अधिकं न भवितुमर्हति। किन्तु यः अध्ययनं करोति, सत्कर्म करोति तस्य शतगुणं लाभः वर्तते। किन्तु यः तत्र वेदान्तपारगः वर्तते, सततं यज्ञादि अनुष्ठानम् अध्ययनं वृत्तिं स्वीकरोति, तस्य दानं तस्मै दीयते चेत् दानं तर्हि तस्य अनन्तं फलं भवति। एवं रूपेण दानस्य वर्तते। अस्तु अस्तु महोदय, तर्हि दानस्य महिमा तु अस्ति एव। अत्र महाकुम्भावसरे दानादिकम् अन्नदानं, विद्यादानं, यज्ञदानं सर्वमपि अत्र आयोज्यमानम् अस्ति। तर्हि महोदय, महाकुम्भस्य आध्यात्मिकता विषये अहं ज्ञातुम् इच्छामि यत् महाकुम्भस्य आध्यात्मिकः पक्षः कः? आध्यात्मिकः पक्षः तस्य वर्तते स्वकीयस्य जीवनस्य उद्धारः। यतोहि अस्माकं तत्र संस्कृतौ चतुर्वर्गफलप्राप्तस्य वर्णनं वर्तते। तथा अर्थः धर्मः अर्थः कामः मोक्षः। तो चतुर्थ फलं किं भवति? मोक्षः। मोक्षस्य साधनम् अस्माकं जीवनस्य मुख्यं स्वरूपं वर्तते। तो कया रीत्या मोक्षः प्राप्नुयात्
तादृशः प्रयत्नः अस्माभिः विधेयः। तो तस्य मोक्षस्य प्राप्ति यत्किमपि अस्माभिः करणीयं भवति तत् अत्र करणीयं। यतो हि मोक्षभूमिरेषा वर्तते। कालिदासोऽपि वर्णयति स्वकीय रघुवंश महाकाव्ये तनुत्यजां नास्ति शरीरबन्धः। अत्र यस्य कस्यचित् चेत् शरीरस्य त्यागः भवति स तत्र वैकुण्ठं लभते अर्थात् मोक्षं प्राप्नोति। ब्रह्मचिन्तनेन शीघ्रमेव मोक्षप्राप्तिः भवति। आम्, तस्य अधिकं महत्त्वं वर्तते। आम्। तर्हि अध्यात्म शब्दस्य कः अर्थः महोदय? आध्यात्म इति शब्द आत्मनि इति अध्यात्म आत्मनि परब्रह्मणि यस्य निष्ठानम् अर्थात् यत् सम्पूर्णेऽपि जगति यत् किमपि वर्तते तस्य स्वरूपस्य ब्रह्मरूपेण दर्शनम्। यं यं पश्यामि तत्तद् भगवत् स्वरूपमेव पश्यामि। भगवत् भिन्नं किमपि तत्त्वं जगति नास्ति इति रूपेण यद् दर्शनं तदेव तत्र अध्यात्मं कथ्यते। तर्हि महोदय अत्र भवता महाकुम्भस्य माहात्म्यं, महाकुम्भे कल्पवासविषये, महाकुम्भस्य आध्यात्मिकं पक्षमपि अत्र अस्माकं दर्शकान् भवान् तत्र वर्णितवान्। वार्तावली कार्यक्रमाय अपि भवता समयः प्रदत्तः, यतोहि भवान् कल्पवासे अस्ति। तत्र अस्माकम् अनुग्रहः भवता स्वीकृतः। वार्तावली कार्यक्रमाय अपि समयः प्रदत्तः, तदर्थं भवते भूरिशः धन्यवादः। सम्यक्। महाकुम्भस्थले साधितेन संवादेन एतेन अवश्यम् उपकृताः भवेयुः ज्ञानपिपासवः दर्शकाः। संवादक्रमात् पश्चात् वार्तावल्याः अग्रिमे क्रमे तु अधुना प्रस्तूयते संस्कृतसङ्गीतनिर्झरी रूपा अस्मदीया विशेषप्रस्तुतिः। पश्यामः अद्य किमस्ति अत्र वैशिष्ट्यम्। नवीन माधुरी धुरीण भक्ति जात जात का तटांत वास दास हंस संस्कृता ही कामदा धुनो तुम्हें मनोमलम कलिंद नंदिनी सदा धुनो तुम्हें मनोमलम कलिंद नंदिनी सदा। बहुशोभनम्। यमुना नद्याः स्तुतिरूपा प्रस्तुतिः एषा भक्तिवर्धनेन सह नदीः प्रति सम्मानभावमपि उपस्थापयति। उचितमेव। मन्ये यथा गीतागता गंगा सप्रबोधनं साधयति सर्वं तथैव प्रबोधनक्षमा संगीतसमागता यमुना अपि। निस्संशयम्। विविधशास्त्रगता सरस्वती अपि एताभ्यां सहैव प्रत्यक्षं संसरेत्। सत्यम्। एतया एव धिया यथा नियमं यथा सारल्यं परं प्रयत्यते अस्माभिः भवदीयवार्तावल्याम्। सम्यक्। अधुना तु पुनः निर्धारितः कालक्रमः वारयति अस्मान् वार्तावल्याः क्रमविस्तृतेः।
अर्धहोरावधिकमेव साहचर्यमेतत् तावत् अवसानमेति सम्प्रति। दर्शकाः, तर्हि गन्तव्यमस्ति अधुना अस्माभिः पुनरागमनार्थं। संस्कृतवैशिष्ट्यान्वितं बहु किमपि अग्रिमे क्रमे दर्शयितुम् अधुना अनुज्ञापयन्तु अस्मान् इति निवेदयन्तः कामयामहे। सर्वतः स्वस्ति समेषां। नमो नमः। विहार रास खेद भेद धीर तीर मारुता गता गिराम गोचरे यदि अनीर चारुता प्रवाह साहचर्य पूत मेदिनी नदी नदा धुनोतु मे मनोमलं कलिन्द नन्दिनी सदा धुनोतु मे मनोमलं कलिन्द नन्दिनी सदा। Thank you.